नंदिश्वर ग्रमथनाध महिष्वराय मन्नार पुष्पा बहु पुष्पसुपूजिताय दशमी मागाराय एमान समस्त रत्न बन्धुओं तो धित्रे एमान समस्त रत्न बरोबर भाव क्या उत्तरे ना यात्रु सुन्दर श्रृंगमों तेरे नो युवा जनजाय। क्तः प्रभवितुम् न चेदेवम् देवो न खलु कुशलस्पन्दितुमपि अरस्त्वा माराध्याम् हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां सम्पांसु तव चरणपङ्केरुह भवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकान विकलम् वहत्येनम् शौरिः कथमपि सहस्रेण शिरसाम् हरः सङ्क्षुभ्यैनम् भजति भसितो धूलन विधिम् अविद्या जडानाम् चैतन्यस्तबकमकरन्द्रश्रुतिझरी दरिद्राणाम् चिन्तामणिगुणनिका जन्म जलधौ निमग्नानाम् दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः मेका नैवासि प्रकटित भीत्यभिनया भयात्रातुम् दातुम् फलमपि च शरण्ये लोकानाम् तव हि शरणेव निपुणौ प्रणत जन सौभाग्य जननी पुरा नारी भूत्वा पुररिपुमपिक्षोभमनयत् स्मरोपित्वा नत्वा रतिनय वपुष वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पम् मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरथः तथाप्येकः सर्वम् हिमगिरिसुते कामपि कृपाम् अपाङ्गात् लब्ध्वा जगदिरमनङ्गो विजयते क्वणत् काञ्चीदामा परीक्षीणा मध्ये परिणत शरच्चन्द्रवदन वदना धनुर्बाणान् पाशम् शृणिमपि दधाना करतलैः पुरस्तादास्ताम्नः पुरमथिदुराहो पुरुषिका सुधा सिन्धोर्मध्ये वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वाम् धन्याः कतिचन चिदानन्दलहरी मही मूलाधारे कमपि मणिपूरे हुतवहम् ितम् स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः

सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चम् सिञ्चन्ति पुनरपि रसाम् नायमः भूमिं, अवाप्य स्वाम् भूमिम् भुजगनिभमध्युष्टवलयम् स्वमात्मानम् कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलयत्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः त्वदीयम् सौन्दर्यम् तुहिनगिरिकन्ये हि न तुलयितुम् कवीन्द्राः कल्पन्ते कथमपि विरिञ्चित् प्रभृतयः यदा लोकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवी नरं वर्षीयांसम् नयन विरसं नर्म सु तवापाङ्गालोके पतितमनुधावन्ति शतशः दलद्वीबन्धाः कुचकलश विस्रस्तसिचयाः हठात् त्रुट्यत् काञ्च्यो क्षितौषट्पञ्चर परिषदस्थरौ यक्नारायणार्तिः अनंतवावे यन्त्रयन्त्रमन्त्रे तं विश्वशम्भुम् पद्मकोशाप्रतिभाषणो विजिणकरा पदोमुखम् अधारिष्ठादिभस्यान् देहआभ्यारेण प्रजक्तवे ज्वलमहारात् नस्कतिवस्त्रहरिषे तस्तोक्षरात् परापरा ओम् अवंकारणं ओम् अथर्वो ओ रात्रा ओ सत्यं ओ तस्मान् महातो पञ्चाशदुदके हुताशे द्वाषष्टिः चतुरधिकपञ्चाशदनिले द्विवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टि ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्जोत्स्ना शुद्धा शशियुत जटा वरत्रा सत्राणस्फटिक घटिका पुस्तककरा सकृन्नत्वा नत्वा कथमिव सताम् सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरीणाः पणितयः कवीन्द्राणाम् चेतः कमलवनबालातपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवती विरिञ्चि प्रेयस्याः गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचा शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वा सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वा देवी वदन कमला मोद मधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवम् सर्वामुर्वीम् अरुणि स्मरति यः भवन्त्यस्य तत्र हरिण शालीन नयनाः ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾ ಇದ್ದೀನಿ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಮುಂದಾಳ ನಿಂತು ಬಂದು ನಿಂತು ಅವ್ರು ಸೇವೆ ಮಾಡ್ಲಿಕ್ಕೆ ಸಿದ್ಧರಾಗಿದ್ದೀನಿ ನಿಮ್ಗೆಲ್ಲ ನಾನು ಮುಖಂ ಬಿಂದು कुचयुगमधस्तस्य तदधो हरार्धम् ध्यायेद्यो हरमहिषिते मन्मथ कला स सद्यः नयति वनिता इत्यतिलघु त्रिलोकीमप्याशुभ्रमयति रवीन्दुस्तनयुगा मङ्गेभ्यः किरण कुरुम्बा हृदि हृदित्वा हिमकर शिलामूर्तिमिव यः ससर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेखा तन्वीम् तव नशि वैश्वानर मयी निष्णाम्णा अप्युपरी तव कला महापद्टव्या नाम सहा जयश्री अनिल कुमार जयश्री अनिल कुमार मूर् पवन कुमार मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीम् भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणाम् इति स्तोतुम् वाञ्छन् कथयति भवानित्वमिति यः तदैव तस्मै यदि यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अत स्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति ं सम्पासु तव चरणपङ्क्तेरुहभवम्